पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम्। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। इदानीं षोडश अध्यायस्य पारायणं कुर्मः। अथ षोडशोऽध्यायः। ॐ श्रीपरमात्मने नमः। श्रीभगवानुवाच द्वौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचं नाभिचाचारः न सत्यं तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानधनान्विताः मोहात् गृहीत्वा सत्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयांश्च प्रलयान्तामुपाश्रिताः कामोपभोगपरमाः एतावदिति निश्चिताः आशापाशसतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यानेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी। अत्र चतुर्दश वदति ते कीदृशः इति सः चिन्तयति असुरगुणसम्पन्नः किं चिन्तयति असौ मया हतः शत्रुः असौ शत्रुः मया हतः मया मारितः सः चिन्तयति एः शत्रुः अस्ति चेत् एषः मया मारितः अनन्तरं हनिष्ये च अपरानपि अन्य शत्रुजनानपि अहं मारयिष्यामि अथवा अहं मारयामि अनन्तरम् अहम् ईश्वरः अहमेव ईश्वरः असुरगुणसम्पन्ना जनाः किं चिन्तयन्ति अहमेव ईश्वरः अहं भोगी अहं सर्वं भोक्तुं मम अर्हता अस्ति सिद्धोऽहम् अहं सर्वदा सिद्धः अस्मि सामर्थ्यशाली अस्मि किमपि कर्तुम् अहं शक्नोमि अहं बलवान् अस्मि अहं सुखी अस्मि ईर्ष्यभावः अहङ्कारभावः अहं सुखी अस्मि अहमेव ईश्वरः अहं मम शत्रुं मारयामि अन्ये कोऽपि भवति चेत् अपि तानपि अहं मारयामि इति सः चिन्तयति भोगार्थं मम जीवनं
अहं सर्वदा यत्किमपि भवतु अहं सिद्धः, मम सामर्थ्यमस्ति, अहं बलवान् अस्मि इति कः चिन्तयति? असुरगुणसम्पन्नाः ईदृशं चिन्तयन्ति इति भगवान् श्रीकृष्णः वदति। अस्तु, इदानीं वयं पुस्तकं स्वीकुर्मः। अद्य चतुर्थी विभक्तिं पठामः। चतुर्थी विभक्ति 36 पाठः, पुटसङ्ख्या 34 चतुर्थी विभक्ति वयं कथं पठितवन्तः पूर्वं? चतुर्थी विभक्ति इति न पठितवन्तः। प्राक्सोपाने भवतु अथवा अत्र अस्माकं शिबिरेषु चतुर्थी अर्थे अन्यरीत्या वयं पठितवन्तः। कृते इति एक अव्ययमस्ति। यथा वयं कृते इति एक अव्ययं योजयामः तदा किं भवति? षष्ठीरूपं भवति चतुर्थी अर्थे। कृते चतुर्थी अर्थे कृते प्रयोगं वयं कृत्वा वयम् अभ्यासं कृतवन्तः। बालकस्य कृते माता मोदकं ददाति। बालकाय माता मोदकं ददाति इति वयं न अभ्यासं न कृतवन्तः। अत्र बालकाय एक चतुर्थी रूपं, किन्तु वयं चतुर्थी रूपं न ज्ञातवन्तः, किन्तु षष्ठी रूपं वयं सम्यक् ज्ञातवन्तः इति कारणात् अतः षष्ठी रूपम् आनयामः, किन्तु चतुर्थ्यर्थे षष्ठी रूपं तु न भवति। अतः किं करणीयम्? अन्य एकः मार्गः अस्ति। कृते इति एक अव्ययं योजयामः चेत् चतुर्थ्यर्थे कृते भवति। यदा कृते भवति तद् षष्ठी रूपं स्वीकरोति, चतुर्थी रूपं न स्वीकरोति इति कारणात् सुलभं भवति। अथवा बालकस्य कृते पुस्तकं ददामि, अथवा बालिकायाः कृते शाटिकां, बालिकायाः कृते किं दद्मः? फलं ददामि। अथवा बालिकायाः कृते, बालकस्य कृते इति कृते उपयुज्य षष्ठीरूपं वयम् आनीतवन्तः, किन्तु अतः अर्थः तु चतुर्थी अर्थे एव। इदानीं वयं साक्षात् चतुर्थी रूपं पठामः। चतुर्थी विभक्ति, किमर्थं चतुर्थी विभक्ति? सम्प्रदाने, चतुर्थी सम्प्रदाने इति सूत्रमस्ति, पाणिनीयसूत्रं। चतुर्थी सम्प्रदाने, सम्प्रदानम् इत्युक्ते किम्? एक संज्ञा एव सम्प्रदानम्, एक कारकं। कारकम् इत्युक्ते किं? क्रियया अन्वेति इति कारकम्। अनन्तरम् एतद् सम्प्रदानम् एक नामकरणम्, एक संज्ञा। अतः तस्य अर्थः कः? कथं वयम् अवगच्छामः सम्प्रदानं कुत्र अस्ति, कस्मिन् पदे सम्प्रदानम् अस्ति इति वयं कथं जानीमः? सूत्राणि सन्ति। अतः यदा कर्मणा यम अभिप्रैति सः सम्प्रदानम् इति एकं सूत्रमस्ति। कर्मणा इत्युक्ते दानकर्मणा, दानक्रिया भवति। यदा दानक्रिया भवति तत्र दानवस्तु भवति, यः करोति सः अपि भवति। इदानीं धनं, दानवस्तु धनम्। अनन्तरं दानं ददाति, कः ददाति? धनिकः ददाति। अतः धनिकः प्रथमाविभक्ति मध्ये अस्ति, ददाति क्रियापदम्, अनन्तरं धनम् अत्र कर्मपदं, धनं ददाति। इदानीं कः स्वीकरोति? यः स्वीकरोति सः सम्प्रदानं। धनिकः भिक्षुकाय धनं ददाति, धनं भिक्षुकाय सम्प्रदानं, तेन कः भिक्षुकः धनं स्वीकरोति। अतः तत्पदं सम्प्रदानं यम् अभिप्रैति सः सम्प्रदानम् इति पाणिनिः उक्तवान्। अतः यः स्वीकरोति अथवा यस्य साहाय्यार्थं भवति सः सम्प्रदानसंज्ञां प्राप्नोति। चतुर्थी सम्प्रदाने इति सूत्रकारणात् तत्र चतुर्थी विभक्ति भवति, एक कारकत्वेन विभक्ति चतुर्थी।
इदानीं रूपाणि अवगतं। यत्र दानक्रिया भवति तत्र एकः ददाति, सः तु कर्ता, अतः प्रथमाविभक्ति मध्ये भवति। किमपि वस्तु, अत्र धनं वा अन्नं वा वस्त्रं वा गृहं वा किमपि ददाति, तद् कर्मपदम्, अतः द्वितीया विभक्ति। कस्य कृते ददाति अथवा कस्याः कृते ददाति, कस्मै ददाति, कस्यै ददाति, कः स्वीकरोति अथवा का स्वीकरोति, सः अथवा सा चतुर्थी विभक्ति मध्ये भवति। माता भिक्षुकाय अन्नं ददाति, माता भिक्षुक्यै, भिक्षुकी भवति भिक्षुक्यै अन्नं ददाति। इदानीं रूपाणि वयं पश्यामः। बालकः भवति चेत् किं? बालकाय, बालकाभ्यां, बालकेभ्यः। अकारान्त पुल्लिङ्गशब्दः बालक, बालकशब्दः। अत्र अकारान्त पुल्लिङ्गशब्दे रामः भवति चेत् किं भवति? रामाय, रामाभ्यां, रामेभ्यः। बालकाय, बालकाभ्यां, बालकेभ्यः इति अकारान्त पुल्लिङ्गे। अनन्तरम् इकारान्त पुल्लिङ्गे किं भवति? कविशब्दः। कवये, कविभ्यां, कविभ्यः। कविशब्द इकारान्त। कवये, मुनिः, मुनये, मुनिभ्यां, मुनिभ्यः। एकवचने, द्विवचने, बहुवचने च रूपत्रयम् अहम् उक्तवान्। अनन्तरं गुरु भवति चेत् उकारान्तं भवति चेत् गुरवे, गुरुभ्यां, गुरुभ्यः। शम्भवे, शम्भुभ्यां, शम्भुभ्यः इति रूपाणि भवन्ति। अनन्तरं पुल्लिङ्गे ऋकारान्त पिता, पित्रे, पितृभ्यां, पितृभ्यः रूपाणि। अस्तु, इदानीम् अत्र स्त्रीलिङ्गरूपाणि पश्यामः। आकारान्त स्त्रीलिङ्ग शब्दः। इदानीं सीता, सीता शब्दः भवति चेत् सीतायै, सीताभ्यां, सीताभ्यः। बालिका, बालिकायै, बालिकाभ्यां, बालिकाभ्यः। बालिकायै, बालिकाभ्यां, बालिकाभ्यः। अत्र स्त्रीलिङ्गे आभ्यः श्रूयते, बालिकाभ्यः। अत्र पुल्लिङ्गे बालकेभ्यः बहुवचने। अत्र पुल्लिङ्गे एकारः श्रूयते, स्त्रीलिङ्गे एकारः न श्रूयते, आकारः श्रूयते। बालिकाभ्यः। महिला, महिलायै, महिलाभ्यां, महिलाभ्यः आकारान्त स्त्रीलिङ्गे। अनन्तरं दीर्घ ईकारान्त स्त्रीलिङ्ग नदी, नद्यै, नदीभ्यां, नदीभ्यः। नद्यै, नदीभ्यां, नदीभ्यः रूपं भवति। ह्रस्व इकारान्तः मतिशब्दः। अत्र एकवचने रूपद्वयं भवति। मत्यै, मतये, मत्यै, मतये, मतिभ्यां, मतिभ्यः रूपं भवति। अनन्तरं उकारान्त स्त्रीलिङ्गशब्दः धेनुः। पुनः ह्रस्व उकारः भवति चेत् तत्र रूपद्वयं भवति। धेन्वै, धेनवे, धेनुभ्यां, धेनुभ्यः चतुर्थी रूपाणि, चतुर्थी विभक्ति रूपाणि। अनन्तरं दीर्घ ऊकारान्तः वधूः। अत्र वध्वै, वधुभ्यां, वधुभ्यः। अत्र एकरूपमेव भवति। नदी भवति चेदपि एकरूपमेव, नद्यै, नदीभ्यां, नदीभ्यः। अत्र पुनः ऋकारान्तस्त्रीलिङ्ग माता, मात्रे, मातृभ्यां, मातृभ्यः रूपाणि। अनन्तरं नपुंसकलिङ्गे वनं शब्दः पुल्लिङ्गवत् भवति। वनाय, वनाभ्यां, वनेभ्यः। ज्ञानाय, ज्ञानाभ्यां, ज्ञानेभ्यः।
इति रूपाणि भवन्ति। पुनः अत्र सर्वनामपदानि भवन्ति। सः तौ ते पुल्लिङ्गे तच्छब्दः। तत्र चतुर्थी विभक्ति मध्ये तस्मै ताभ्यां तेभ्यः, स्त्रीलिङ्गे तस्यै ताभ्यां ताभ्यः, पुल्लिङ्गे तेभ्यः, स्त्रीलिङ्गे ताभ्यः। अनन्तरं नपुंसकलिङ्गे पुल्लिङ्गवत् तस्मै ताभ्यां तेभ्यः। अनन्तरं एतस्मै पुल्लिङ्गे एतस्मै एताभ्यां एतेभ्यः, स्त्रीलिङ्गे एतस्यै एताभ्यां एताभ्यः, नपुंसकलिङ्गे एतस्मै एताभ्यां एतेभ्यः। किं शब्दः? अत्र पुल्लिङ्गे कस्मै काभ्यां केभ्यः, स्त्रीलिङ्गे कस्यै काभ्यां काभ्यः, नपुंसकलिङ्गे पुनः पुल्लिङ्गवत् कस्मै काभ्यां केभ्यः। अनन्तरं मह्यम् अस्मत् शब्दः, मह्यम् अवाभ्याम् अस्मभ्यं, तुभ्यं युवाभ्यां युष्मभ्यं, युष्म शब्दः तुभ्यं युवाभ्यां युष्मभ्यम् इति रूपाणि भवन्ति। अनन्तरं भवान् भवति चेत् भवते भवद्भ्यां भवद्भ्यः, भवती भवत्यै भवतीभ्यां भवतीभ्यः, नदी शब्दवत् भवति इति इदानीं वयं रूपाणि दृष्टवन्तः। इदानीम् अत्र सर्वम् अत्र पुस्तकेषु सन्ति। पुनः पुनः किञ्चित् अभ्यासं कुर्वन्तु, पठन्तु, ज्ञानं भवति एव। अत्र पुस्तके किम् अस्ति वयं पठामः। ग्राहकः आपणिकः, ग्राहकः आपणिकाय धनं ददाति, एका दानक्रिया भवति। ददाति, किं ददाति? धनं ददाति, अतः कर्मपदं। कः ददाति? ग्राहकः ददाति। अनन्तरं आपणिकाय ददाति, धनं कः स्वीकरोति? आपणिकः स्वीकरोति, अतः आपणिक एव सम्प्रदानम्, अतः सः चतुर्थी मध्ये भवति, अतः आपणिकाय धनं ददाति। अनन्तरं छात्रा शिक्षिका, छात्रा शिक्षिकायै पुष्पं ददाति। अनन्तरं पत्रवाहकः गृहिणी, पत्रवाहकः गृहिण्यै पत्रं ददाति, गृहिण्यै। धनिकः मित्राय उपायनं ददाति, उपायनम् इत्युक्ते गिफ्ट्, उपायनं ददाति। माता पुत्राय पायसं ददाति, नेता कृषकाय क्षेत्रं ददाति, जनाः भिक्षुकाय नाणकं ददाति, युवकः वृद्धायै, वृद्धा वृद्धायै स्त्रीलिङ्गम् उपनेत्रं ददाति, सखी महिलायै छत्रं ददाति, वैद्यः रुग्णायै किं ददाति? औषधं ददाति। अनन्तरं वैद्यः रुग्णायै पठितवन्तः किल, वैद्यः रुग्णायै औषधं यच्छति, यच्छति ददाति समान अर्थे भवति, यच्छति वदतु अथवा ददाति वदतु, समान अर्थे भवति। अग्रजः भगिन्यै वस्त्रं ददाति, पितामहः जनन्यै जननी जनन्यै आशिषं ददाति, पतिः पत्न्यै आभूषणं यच्छति, यच्छति ददाति। अनन्तरम् अत्र अवधेयं, युवकः युवकौ युवकाः, महिला महिले महिलाः, पुत्री पुत्र्यौ पुत्र्यः, मित्रं मित्रे मित्राणि, पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे पदानि सन्ति अत्र। पुनः तत्र चतुर्थी विभक्ति अपि रूपाणि दत्तानि। युवकाय युवकाभ्यां युवकेभ्यः, महिलायै महिलाभ्यां महिलाभ्यः, पुत्र्यै पुत्रीभ्यां पुत्रीभ्यः, मित्राय मित्राभ्यां मित्रेभ्यः। वयम् एकवारं दृष्टवन्तः।
अनन्तरम् अत्र एकः अभ्यासः अस्ति पितामहः जनकाय प्रसादं ददाति पितामहः जनकाय प्रसादं ददाति जनकः जनन्यै प्रसादं ददाति जननी अग्रजायै अग्रजायै प्रसादं ददाति अग्रजा अनुजाय प्रसादं ददाति पुल्लिङ्गपदम् अनुजाय अनुजः पितामह्यै स्त्रीलिङ्गपदं पितामह्यै प्रसादं ददाति पितामही पितामहाय प्रसादं ददाति रामाय पितामहाय अस्तु अनन्तरम् अन्य एक अभ्यासः अस्ति कोष्ठके विद्यमानानां शब्दानां साहाय्येन वाक्यानि रचयन्तु स्वामी अस्ति अनन्तरं सेवकाः वेतनम् अत्र बहुवचन अभ्यासः अत्र स्वामी स्वामी इत्युक्ते यजमानः स्वामी सेवकेभ्यः वेतनं ददाति गृहिणी भिक्षुकेभ्यः अन्नं ददाति अधिकारी सैनिकेभ्यः पुरस्कारं ददाति प्रधानाचार्यः छात्रेभ्यः प्रमाणपत्रं ददाति आपणिकः ग्राहकेभ्यः वस्तूनि ददाति अनन्तरं कोष्ठकस्य साहाय्येन राष्ट्रपतिः केभ्यः पुरस्कारं ददाति इति लिखन्तु अत्र पुनः वैज्ञानिके एकवचने एकपदमस्ति अनन्तरं तस्य एव बहुवचनपदं तादृशमस्ति वैज्ञानिकः वैज्ञानिकाः पंडितः पंडिताः अनन्तरं बालिका बालिकाः गायिका गायिकाः नर्तकी नर्तक्यः कवयत्री कवयत्र्यः मित्रं मित्राणि पुल्लिङ्गपदानि नपुंसकलिङ्गपदानि स्त्रीलिङ्गपदानि दत्तानि उदाहरणं राष्ट्रपतिः वैज्ञानिकाय पुरस्कारं ददाति अनन्तरं राष्ट्रपतिः तत्र बहुवचनरूपमपि वदामः एव राष्ट्रपतिः वैज्ञानिकेभ्यः पुरस्कारं ददाति अत्र लिखितमस्ति अनन्तरं राष्ट्रपतिः पंडिताय पुरस्कारं ददाति राष्ट्रपतिः पंडितेभ्यः पुरस्कारं ददाति राष्ट्रपतिः बालिकायै पुरस्कारं ददाति राष्ट्रपतिः बालिकाभ्यः पुरस्कारं ददाति राष्ट्रपतिः गायिकायै पुरस्कारं ददाति राष्ट्रपतिः गायिकाभ्यः पुरस्कारं ददाति राष्ट्रपतिः नर्तक्यै पुरस्कारं ददाति राष्ट्रपतिः नर्तकीभ्यः पुरस्कारं ददाति अनन्तरं राष्ट्रपतिः कवयित्र्यै पुस्तकं ददाति अथवा पुरस्कारं ददाति राष्ट्रपतिः कवयित्रीभ्यः पुरस्कारं ददाति राष्ट्रपतिः मित्राय पुरस्कारं ददाति राष्ट्रपतिः मित्रेभ्यः पुरस्कारं ददाति ये सर्वं भवता वक्तव्यमेव किन्तु अधिकसमये गच्छति अनन्तरं युगपत् सर्वे वदन्ति इति कारणात् सर्वे श्रोतुं न शक्नुवन्ति इति एका प्रार्थना आसीत् अतः भवान् एव यदा वदति चेत् स्पष्टं भवति अनन्तरं वयम् एतत् श्रोतुं शक्नुमः इति उक्तवन्तः अतः अहमेव अभ्यासम् अत्र वदामि पूर्णतया सर्वं पठामि इति न आरम्भे किञ्चित् भवतु एकेन कारणेन चतुर्थी रूपाणि वयं प्राक् सोपाने वयं न पठितवन्तः इति कारणात् तावदेव किन्तु पुनः पुनः वयं शब्द एष पुस्तकानि सन्ति एक शब्दमञ्जरी अस्ति शब्दमञ्जरीं क्रीणातु अथवा अन्य एक पुस्तकं एतत् पुस्तकं क्रीणन्तु एक पुस्तकं स्वीक्रीणन्तु रूपचन्द्रिका रूपाणि तत्र मिलन्ति अनन्तरम् अत्र अन्य एक अस्ति पाठः एतानि वाक्यानि उच्चैः पठन्तु नेता प्रतिनिधये उपायनं ददाति प्रतिनिधिः इदानीम् इकारान्त उकारान्त शब्दान् उपयुज्य अत्र वाक्यानि भवन्ति उपायनं पूर्वमेव उक्तवान् गिफ्ट् गुरुः वटवे आशिषं ददाति वटुः वटुः इत्युक्ते छात्रः इति अर्थे भवति अत्र वटुः लघु बालकः वटुः अनन्तरम् आपणिकः उपभोक्त्रे वस्तु ददाति उपभोक्तृ उपभोक्ता
ते कन्स्यूमर् अर्थे भवति उपभोक्ता तद् ऋकारान्त प्रातिपदिकम् उपभोक्तृ उपभोक्ता प्रथमा विभक्ति मध्ये भवति अथवा उपभोक्त्रे कृषकः धेनवे सस्यं ददाति धेन्वै अपि अन्यरूपम् अस्ति अत्र एकरूपं स्वीकृतवन्तः धेनवे सस्यं ददाति श्वश्रूः वध्वै कङ्कणानि ददाति बालः मात्रे मात्रे इत्युक्ते किमपि मात्रे तमिळ् मात्रे न मातृ शब्दस्य चतुर्थी एकवचनं मात्रे मात्रे फलं ददाति मातुः कृते अर्थे मात्रे भक्तः मूर्तये पुष्पम् अर्पयति सर्वं चतुर्थी अनन्तरम् अत्र पुनः अग्रिमपुटे एक अस्ति टेबल कोष्ठकम् अत्र वैज्ञानिकः अकारान्त इकारान्त उकारान्त पुल्लिङ्गपदानि अनन्तरम् आकारान्त ईकारान्त इकारान्त उकारान्त ऋकारान्त स्त्रीलिङ्गपदानि अनन्तरं नपुंसकलिङ्गपदानि पदानि दत्तानि तेषां चतुर्थीरूपाणि अपि दत्तानि उदाहरणार्थं वैज्ञानिकः वैज्ञानिकाय वैज्ञानिकाभ्यां वैज्ञानिकेभ्यः कविः कवये कविभ्यां कविभ्यः अतिथिः अतिथये अतिथिभ्याम् अतिथिभ्यः राष्ट्रपतिः राष्ट्रपतये राष्ट्रपतिभ्यां राष्ट्रपतिभ्यः गुरुः गुरवे गुरुभ्यां गुरुभ्यः हिन्दुः हिन्दवे हिन्दुभ्यां हिन्दुभ्यः अनन्तरं भ्राता भ्रात्रे भ्रातृभ्यां भ्रातृभ्यः अभियन्ता अभियन्ता इत्युक्ते इंजिनियर् अभियन्त्रे अभियन्त्रिभ्याम् अभियन्त्रिभ्यः अनन्तरं शिक्षिका शिक्षिकायै स्त्रीलिङ्गपदम् एकं शिक्षिकायै शिक्षिकाभ्यां शिक्षिकाभ्यः भगिनी दीर्घ ईकारान्त भगिन्यै भगिनीभ्यां भगिनीभ्यः मूर्तिः मूर्त्यै मूर्तये मूर्तिभ्यां मूर्तिभ्यः अनन्तरम् अत्र धेनुः धेन्वै धेनवे धेनुभ्यां धेनुभ्यः तनुः तनुः इत्युक्ते शरीरं तनुः तनुः तन्वै तनवे स्त्रीलिङ्गपदं तन्वै तनवे तनुभ्यां तनुभ्यः रज्जुः रज्जुः कयर् रज्जुः रज्जवे रज्ज्वै रूपद्वयं रज्जुभ्यां रज्जुभ्यः वधूः वध्वै वधूभ्यां वधूभ्यः अनन्तरं माता मात्रे मातृभ्यां मातृभ्यः मित्रं मित्राय मित्राभ्यां मित्रेभ्यः वारी इत्युक्ते जलं वारिणे वारिभ्यां वारिभ्यः वस्तु वस्तूने वस्तुभ्यां वस्तुभ्यः इति रूपाणि भवन्ति अनन्तरम् अत्र अभ्यासः दत्तः सर्वं रूपं वयं जानीमः चेत् तत्र पूरयितुं शक्नुमः सारथिः अस्ति चेत् अत्र किं भवति सारथये सारथिभ्यां सारथिभ्यः सेनापतिः सेनापतये सेनापतिभ्यां सेनापतिभ्यः प्रतिनिधिः प्रतिनिधये प्रतिनिधिभ्यां प्रतिनिधिभ्यः वटुः वटवे वटुभ्यां वटुभ्यः दत्तमस्ति शत्रुः शत्रवे शत्रुभ्यां शत्रुभ्यः अनन्तरं दस्युः दस्युः इत्युक्ते असुरः दस्युः दस्यवे दस्युभ्यां दस्युभ्यः पिता पित्रे पितृभ्यां पितृभ्यः पित्रे पितृभ्यां पितृभ्यः नेता नेत्रे नेतृभ्यां नेतृभ्यः अधिवक्ता अधिवक्ता अड्वकेट् अधिवक्ता ऋकारान्त प्रातिपदिकम् अधिवक्तृ अधिवक्ता अधिवक्त्रे अधिवक्तृभ्याम् अधिवक्तृभ्यः भूमिः भूम्यै भूमये भूमिभ्यां भूमिभ्यः सर्वं भवति सन्ततिः सन्तत्यै सन्ततये सन्ततिभ्यां सन्ततिभ्यः मूर्तिः मूर्त्यै मूर्तये मूर्तिभ्यां मूर्तिभ्यः धेनुः सर्वं पठितवन्तः धेनुः रज्जुः सर्वं पठितवन्तः तत्र पूरयन्तु तावदेव सर्वं वयं पठितवन्तः एव भवन्तः पूर्वम् उक्तं भवन्तः अत्र पूरयन्तु अनन्तरम् अत्र किम् अस्ति वाक्यं रचयतु इति अस्ति नेता अनन्तरं कविः कवयः एकवचनरूपं बहुवचनरूपं राङ्गवाणी राङ्गवाणी इति अङ्गवस्त्रं राङ्गवं राङ्गवाणी नेता कवये राङ्गवाणी ददाति
नेता कविभ्यः राङ्गवाणी ददाति। अनन्तरं गृहस्थः किं ददाति? अतिथये, अतिथिः अस्ति, अतिथये किमपि ददाति। गृहस्थः अतिथिभ्यः पानीयं ददाति। अनन्तरं माता शिशवे क्रीडनकानि ददाति। माता शिशुभ्यः क्रीडनकानि ददाति। एतत् सर्वं भवन्तः कर्तुं शक्नुवन्ति। भवान् व्यक्तिः स्त्रीलिङ्गपदम्, अतः व्यक्तये अथवा व्यक्त्यै वस्त्राणि ददाति। अनन्तरं भवान् ददातु, भवतु भवान् ददातु। भवान् व्यक्तये वस्त्राणि ददातु। भवान् व्यक्त्यै वस्त्राणि ददातु। भवान् व्यक्तिभ्यः वस्त्राणि ददातु। अनन्तरम् अध्यक्षः श्रोता, श्रोता भवति। अध्यक्षः श्रोत्रे उपायनानि ददाति। अध्यक्षः श्रोतृभ्यः उपायनानि ददाति इति भवन्तः पूरयन्तु। अनन्तरम् आवरणे विद्यमानस्य शब्दस्य चतुर्थी विभक्तिरूपाणि रिक्तस्थानानि पूरयन्तु। अत्र द्विवचनं प्रतिनिधिः प्रतिनिधी द्विवचनमस्ति। अतः द्विवचनरूपाणि वयं जानीमः एव, आभ्याम् आभ्यां योजयति। स्वामी प्रतिनिधिभ्यां धनं यच्छति। सः मित्रे, मित्रं मित्रे मित्राणि द्विवचनरूपं। चतुर्थी मध्येपि पुनः द्विवचनरूपं। सः मित्राभ्याम् उपायनानि ददाति। अनुजा बन्धुभ्यां मधुरं यच्छति। बन्धु द्विवचनरूपम्, अतः बन्धुभ्याम्। अध्यक्षः नर्तक्यौ, नर्तकी नर्तक्यौ नर्तक्यः, पुनः द्विवचनं, पूर्णतया द्विवचनाभ्यासः अत्र। अध्यक्षः नर्तकीभ्यां पुरस्कारं ददाति। अहं भ्रातृभ्यां वस्त्राणि यच्छामि। अधिकारी सेविकाभ्यां रूप्यकाणि ददाति। अग्रजः धेनुभ्यां, धेनु इति लिखितमस्ति, जागरूकतया पश्यन्तु। परीक्षा समये अपि जागरूकतया पश्यन्तु। धेनुः लिखितमस्ति वा, धेनु लिखितमस्ति वा इति, अथवा धेनवः इति लिखितमस्ति वा। धेनवः भवति बहुवचनरूपं, धेनुभ्यः इति वक्तव्यं। धेनु इत्युक्ते धेनुभ्याम् इति अत्र लेखनीयं। धेनुः इत्युक्ते धेनवे धेन्वै इति लेखनीयम्। अग्रजः धेनुभ्यां तृणानि यच्छति। भवान् कार्यकर्तृभ्यां मोदकानि ददाति। पुत्रः मातृभ्यां फलानि यच्छति। अस्तु, अनन्तरम् अत्र सर्वनामपदानां रूपाणि दत्तानि, अहं पूर्वमेव उक्तवान्, तत् स्किप् कुर्मः। पुनः अत्र अभ्यासः अस्ति, तान् उपयुज्य। बालाः रुदन्ति। तेभ्यः चाकलेहं यच्छन्तु। अग्रिम बालिकाः जयं प्राप्तवत्यः। ताभ्यः, अत्र ताः दत्तमस्ति एव, ताः तस्य चतुर्थीरूपम् आवश्यकं। ताः स्त्रीलिङ्गपदं, सर्वनामपदं, बहुवचनम्, अतः चतुर्थी बहुवचनम् अपेक्षितं तद् शब्दस्य। ताभ्यः पारितोषिकं दत्तवन्तः। कार्यकर्तारौ श्रान्तौ स्तः। तौ, पुनः तौ, सः तौ ते, तौ द्विवचनमस्ति, अतः ताभ्यां वयं पानकं दद्मः। अनन्तरं संस्कृतभारती सेवां करोति। संस्कृतभारती स्त्रीलिङ्गपदं, सा इति दत्तमस्ति। सा अत्र तस्यै, तस्यै सहकारं यच्छन्तु। अनुजः रुग्णः अस्ति। सः अत्र तस्मै, तस्मै औषधं ददामि। एका एव लेखनी अस्ति। का ददानि, का स्त्रीलिङ्गपदम्, अतः कस्यै चतुर्थीरूपम् अत्र स्थापयामः। का स्त्रीलिङ्गं प्रश्न, अनन्तरम् एकवचने अस्ति इति कारणात् कस्यै उचितरूपम् अत्र स्थापयामः, चतुर्थीरूपं। कस्यै ददानि, लोट्। अनन्तरं सर्वे सेवां कर्तुम् इच्छन्ति।
ते अवसरं कल्पयामः, तेभ्यः अवसरं कल्पयामः। कल्पयामः इत्युक्ते वयं क्रियेट् कुर्मः इति अर्थे। अत्र बहूनि पुस्तकानि सन्ति, काः काभ्यः दद्मः, काभ्यः दद्मः। अनन्तरं तादर्थे चतुर्थी, यावत्पर्यन्तं वयं किं दृष्टवन्तः, अत्र कारकत्वे चतुर्थी, कारकं क्रियया सम्बन्धः, अतः सम्प्रदानकारककारणात् चतुर्थी। इदानीं तादर्थे चतुर्थी, एक गियर् चेञ्ज् भवति। इदानीं हिरण्यमस्ति, अनन्तरं कुण्डलं, कुण्डलं करोति। अत्र धनं क्रीणाति एक युवकः अथवा युवती, युवती एव कुण्डलं धरति किल, युवती। अत्र कुण्डलाय हिरण्यं क्रीणाति, कुण्डलाय। इदानीम् अत्र कुण्डलाय चतुर्थी विभक्ति मध्ये भवति, हिरण्यं प्रथमा विभक्ति, कुण्डलाय हिरण्यम्। अनन्तरम् इदानीं पश्यतु, मम युतकम् अस्ति, युतकनिर्माणम् आवश्यकम्। अतः अहं किं करोमि, अहं वस्त्रं क्रीणामि। किमर्थं वस्त्रं क्रीणामि इदानीं, युतकाय वस्त्रं क्रीणामि। इदानीम् अत्र पश्यतु, सम्बन्धः कथमस्ति, स्वर्णम् अस्ति, हिरण्यम् इत्युक्ते स्वर्णं, स्वर्णम् अस्ति, अनन्तरं माला अस्ति, मालायै स्वर्णं, माला आकारं स्त्रीलिङ्गं, मालायै स्वर्णम्। इदानीं माला अपि एक नामपदं, स्वर्ण अपि एक नामपदं, नामपदं मध्ये एक सम्बन्धः। कीदृशसम्बन्धः अस्ति, प्रकृति विकृति, विकृति भावः, प्रकृति विकृति। अत्र प्रकृति किं, स्वर्णं, स्वर्णमेव अत्र मालारीत्या विकृतिं, प्रकृति विकृति भावः अस्ति, यत् विकृतिं प्राप्नोति तद् चतुर्थी रूपं स्वीकरोति। अत्र कुण्डलाय हिरण्यं, मालायै हिरण्यम्। अनन्तरं युतकं, युतकाय वस्त्रं, मृत्तिका, मृत्तिकां वयम् आनयामः किम, घटनिर्माणार्थम्। अतः केवलम् एकः घटः न, बहवः घटाः निर्मिताः भवन्ति। अतः घटेभ्यः मृत्तिका, मृत्तिका एव घटरीत्या अत्र विकृतिं प्राप्नोति। अतः यत्र प्रकृति विकृति भावः अस्ति, तत्र विकृति किं रूपं स्वीकरोति, चतुर्थी रूपं स्वीकरोति, विकृति। अन्य अत्र पुस्तके प्रकृति विकृति भावः न, उदाहरणानि न सन्ति, प्रायः विस्मृतवन्तः इति अहं चिन्तयामि। बट् अस्माकं सम्भाषणाय आवश्यकम् इति अहम् उक्तवान्, स्मरन्तु। एकवस्तु मूलवस्तु अन्यरीत्या तस्य आविष्कारः भवति चेत्, विकृति इत्युक्ते परिणामः भवति चेत्, यत् परिणामवस्तु चतुर्थी रूपं स्वीकरोति। अनन्तरं नवनीतम् अस्ति, घृतम् अस्ति, नवनीतं घृताय, घृताय नवनीतम् आनीतवान्, प्रश्नः। अन्य एकः अपि अस्ति, अत्र उपकार्यम् उपकारक इति अपि भवति। उदाहरणार्थं सर्वकारः किं करोति, छात्राणां कृते द्विचक्रिकां यच्छन्ति, छात्राणां कृते द्विचक्रिकां यच्छन्ति। इदानीं द्विचक्रिकाः क्रीणाति सर्वकारः,
अत्र छात्रेभ्यः द्विचक्रिकाः सन्ति। छात्रेभ्यः द्विचक्रिकाः क्रीताः। इदानीम् अत्र प्रकृति विकृति भावः नास्ति। अत्र द्विचक्रिकाः अनन्तरम् अत्र छात्राः तेषां कृते एव एतत् इदानीं क्रयणमेव अभवत्। दानक्रिया भवतु दानक्रिया यावत्पर्यन्तं न अभवत्। अनन्तरम् इदानीं मम पत्न्याः जन्मदिनम् अहं किं करोमि चिन्तयामि तस्य कृते अहं शाटिकां क्रीणामि इति। अतः अहं किं करोमि पोतीस् गच्छामि। मम पत्नी किमपि न जानाति। अहं पोतीस् गच्छामि अनन्तरं शाटिकां क्रीणामि। शाटिका मम पत्न्यै शाटिका। इदानीं पत्न्याः कृते अहं न दत्तवान्। पत्न्यै शाटिका। एषा शाटिका मम पत्न्यै अहं क्रीतवान्। शाटिकां क्रीतवान्। अस्तु अतः अत्र चतुर्थी विभक्ति भवति। अनन्तरम् इदानीम् अहं पोतीस् गच्छामि। किमर्थं गच्छामि? शाटिकां क्रेतुं पोतीस् गच्छामि। अतः शाटिकां क्रेतुं पोतीस् गच्छामि। इदानीं क्रेतुं निष्कासयामि। तदा किं भवति? शाटिकायै अहं शाटिकायै पोतीस् गच्छामि। अहं भोजनाय शरणभवनं गच्छामि। अत्र पश्यतु, अहं भोजनं कर्तुं शरणभवनं गच्छामि। अत्र तुमुन् तुमन्तं वयं जानीमः इति कारणात् अहं वदामि। अभ्यासः अभवत् प्राक्सोपाने। अहं शरणभवनं गच्छामि। अहं भोजनं कर्तुं शरणभवनं गच्छामि। कर्तुं तुमन्तं निष्कासयामि। तुमन्तस्य कर्मपदं भोजनम्। अनन्तरं गमनस्य कर्मपदं शरणभवनम्। अत्र कर्मपदद्वयम् अस्ति। अहं भोजनं कर्तुं शरवणभवनं गच्छामि। अहं गच्छामि तस्य कर्मपदं शरवणभवनम्। अहं भोजनं कर्तुं किं कर्तुं गच्छामि? भोजनं कर्तुं। भोजनम् अत्र तुमन्तपदस्य कर्मपदम्। इदानीम् अहं किं करोमि? तुमन्तपदं निष्कासयामि। यदा अहं तुमन्तपदं निष्कासयामि तदा तुमन्तपदस्य कर्मपदं चतुर्थी विभक्तिं स्वीकरोति। अतः अहं भोजनाय शरणभवनं गच्छामि। माता क्षीरं क्रेतुम् आपणं गच्छति। माता क्षीराय आपणं गच्छति। स्पष्टम्? अतः एतत् सर्वं तादर्थे भवति। अत्र अभ्यासः अस्ति। वयं अन्य एकः कम् उद्दिश्य? इदानीम् अत्र पिता किं करोति? लेखनीम् आनयति। पुत्रः पृष्टवान् मम लेखनी आवश्यकी इति। अतः पिता लेखनीम् आनयति। पुत्र अत्र लेखनीं स्थापयति। मातरं वदति पुत्राय लेखनी। एषा लेखनी पुत्राय लेखनी। इदानीं पश्यतु, पुत्राय लेखनी। तादृशमपि अत्र चतुर्थी विभक्ति भवति। इदानीं पश्यामः। सेवकः चित्रकाराय फलकम् आनयति।
चित्रकारः आगतवान् फलकम् आवश्यकम् अतः चित्रकाराय फलकम् आनयति अत्र दानक्रिया अस्ति वा दानक्रिया किमपि नास्ति चित्रकारः आगतवान् चित्रकाराय फलकम् आनयति सेवकः चित्रकारः फलके चित्रं लिखति अनन्तरं गच्छति एव फलकं स्वीकृत्य न गच्छति अतः एम् उद्दिश्य अत्र एकः उद्देशः अस्ति एकार्थम् एकं फलकम् अतः तत्र चित्रकाराय फलकम् आनयति सेवकः अनन्तरम् अत्र पत्नी अस्ति मिष्टान्नम् अस्ति सेवकः पत्न्यै मिष्टान्नम् आनयति पत्नी पृष्टवती मिष्टान्नम् आनयतु इति गृहे सेवकः अस्ति सेवकः मिष्टान्नम् आनयति सः ददाति वा न ददाति अत्र स्थापयित्वा गच्छति सः किन्तु पत्न्यै सेवकः मिष्टान्नम् आनयति इदानीं पश्यति किल पूर्वं तु दानक्रिया इति आसीत् इदानीम् अत्र दानक्रिया न चलति सः सेवकः दानं करोति वा न करोति सेवकः यजमानी वदति अतः सेवकः आनयति अनन्तरं तत्र महिलायै आनयति अनन्तरं त्वम् अल्पारं सेवकः तुभ्यम् अल्पारम् आनयति सेवकः भवत्यै कागदानि आनयति सेवकः मह्यं तक्रम् आनयति मम कृते तक्रम् आनयति मह्यं तक्रम् आनयति ये सर्वं तादर्थे चतुर्थी अत्र शीर्षके आगच्छति अनन्तरं पूर्वं यत् उक्तवान् तदपि तादर्थे युतकाय वस्त्रं तदपि तादर्थे घटाय अथवा घटेभ्यः मृत्तिका तदपि तादर्थे अनन्तरं युवकः कार्यालये क्रीणाति युवकः कार्यालयाय सङ्गणकं क्रीणाति अनन्तरं स्यूतं युवकः स्यूतं क्रीणाति एतस्मै एषः दत्तमस्ति एतस्मै बालकाय स्यूतं क्रीणाति अथवा एतस्मै अनुजाय स्यूतं क्रीणाति अत्र सर्वनाम शब्दस्य अभ्यासः अस्ति क्रीणाति अनन्तरं सा घटीं क्रीणाति युवकः तस्यै सा अस्ति तस्यै घटीं क्रीणाति अत्र पश्यतु दानक्रिया न भवति क्रीणाति तस्यै अथवा बालिकायै अथवा अग्रजायै युवकः अग्रजायै अथवा तस्यै अग्रजायै घटीं क्रीणाति अनन्तरं कस्यै युवकः कस्यै लेखनीं क्रीणाति बालिकायै क्रीणाति सर्वे पुस्तकानि क्रीणाति युवकः सर्वेभ्यः पुस्तकानि क्रीणाति सर्वेषां कृते वितरणं कर्तुं सः सर्वेभ्यः पुस्तकानि क्रीणाति वस्तूनि आनयति किमर्थं वस्तूनि आनयति युवकः गृहाय वस्तूनि आनयति अत्र सर्वम् अस्ति अहं पठितवान् अनन्तरम् अन्य उपपदविभक्ति एतत् उपपदविभक्ति नास्ति तादर्थे विभक्ति अनन्तरम् उपपदविभक्ति महोदय तत्र सर्वस्मै इति अपि भवितुम् अर्हति वा महोदय कुत्र युवकः सर्वे पुस्तकानि क्रीणाति वदतु सर्वस्मै इति भवतिम् अर्हति वा महोदय सर्वस्मै कथम् अत्र किं पदं दत्तमस्ति सर्वे पदम् एकवचनं वा द्विवचनं वा बहुवचनं वा आं महोदय बहु सर्व इति आं महोदय सर्वे इति अस्ति महोदय आं बहुवचने अस्ति अतः बहुवचनरूपमेव स्वीकरणीयं किल सर्वेभ्यः एव भवति आं महोदय सर्वेभ्यः एव शुद्धम् अन्ये सर्वम् अशुद्धं भवति अस्तु महोदय सर्वस्मै भवति उक्तवती किल आम् कदा सर्वस्मै भवितुम् अर्हति भवती एव वदतु सर्व इति भवति चेत्
सर्वे न सर्व इति सर्व भवति इति चेत् भवति तत्र चेदेव सर्व महोदय अवगतं महोदय धन्यवादः इदानीं सर्वा भवति चेत् अहं न त्यजामि सर्वा भवति चेत् महोदय सर्वा भवति चेत् अत्र किं वक्तव्यं सर्वस्यै सर्वाः भवति चेत् सर्वेभ्यः इति भवति सर्वेभ्यः सर्वेभ्यः अशुद्धं महोदय सर्वाः भवति चेत् एका भगिनी उक्तवती सर्वाभ्यः सर्वाभ्यः एव शुद्धं स्त्रीलिङ्गे एकारः न श्रूयते आं महोदय स्त्रीलिङ्गे तु एकारः न श्रूयते पुल्लिङ्गे नपुंसकलिङ्गे एकारः श्रूयते सर्वेभ्यः भवति आं महोदय न इदानीं सर्वाभ्यः एव आं महोदय अवगतं महोदय आं महोदय उत्तमम् अस्तु महोदय एकः लघु सन्देहः मिष्टान्नम् इत्युक्ते किं मिष्टान्नं मिष्टान्नम् इत्युक्ते लड्डुकम् एकं मिष्टान्नं अस्तु महोदय जिलेबी एकं मिष्टान्नं जाङ्ग्री एकं मिष्टान्नं अस्तु महोदय अतः किं करणीयं बहु गृहे करोतु खादतु सम्यक् तिष्ठति मनसि अद्य अहं मिष्टान्नं खादितवती अस्तु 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 अनन्तरम् अत्र किं भवति उपपदविभक्ति उपपदविभक्ति कः अर्थः इत्युक्ते कारकत्वेन नास्ति एक कारकम् अस्ति इति कारणात् सम्प्रदानकारकम् अतः चतुर्थी इति नास्ति अत्र एक पदं भवति तस्य तत् पदं कुत्र अन्वेति अत्र सम्बन्धः सम्बन्धपदम् एक विभक्तिं स्वीकरोति चेत् निर्दिष्टविभक्तिं स्वीकरोति चेत् तत्र एतदस्ति उपपदविभक्ति अस्ति उदाहरणार्थं नमः यदा नमः भवति नमः सम्बन्धः कुत्र सम्बन्धः शिवः अस्ति अनन्तरं नमः अस्ति अथवा गुरुः अस्ति नमः अस्ति नमः अथवा गुरुद्वयोः मध्ये सम्बन्धः इदानीम् अस्ति बालकः एव अनन्तरं गुरुः गुरवे नमः नमः इति पदम् अस्ति इति कारणात् सम्बन्धपदं चतुर्थी विभक्ति एव स्वीकरोति गुरवे नमः शिवाय नमः रामाय नमः सरस्वत्यै नमः पार्वत्यै नमः एक विषयः नमः अन्येपि भवति स्वस्ति इति पदं भवति चेदपि प्रजाभ्यः स्वस्ति जनेभ्यः स्वस्ति इति स्वस्ति अपि चतुर्थी एव स्वीकरोति अत्र न दत्तं किन्तु जानन्तु अनन्तरम् अन्य पदत्रयं भवति स्वाहा स्वदा वषट् यदा होमकार्यं भवति तदा स्वाहा इति वदन्ति अग्नये स्वाहा अनन्तरं शम्भवे स्वाहा इन्द्राय स्वाहा इति यदा गृहे होमकार्यं भवति यदा आहुतिं दद्मः तदा स्वाहा इति पदं भवति देवाः भवन्ति देवानां कृते स्वदा तदा भवति चेत् पितॄणाम् अस्माकं पूर्वजानां कृते यदा भवति तदा पितृभ्यां स्वदा मातृभ्यां स्वदा इति स्वदा भवति यदा पितृवर्गः भवति मातृवर्गः अस्माकं पूर्वजानां कृते यदा आहुतिः भवति तदा स्वदा अनन्तरं वषट् अपि अस्ति वषट् कुत्र भवति गृहे न भवति बहिः किमपि मन्दिरे अथवा किमपि मैदाने एक यागकार्यं भवति चेत् तत्र इन्द्राय वषट् इति वदन्ति वषट् इति प्रयोगः अत्र स्वदा स्वाहा अधिकं न कुर्वन्ति वषट् इति तत्र प्रयोगः भवति गृहे वषट् प्रयोगः नास्ति तत्र बहिः वषट् इति भवति रुद्राय वषट् इन्द्राय वषट् वायवे वषट् इति वदन्ति तत्रापि चतुर्थी विभक्ति अनन्तरम् अन्य रुच् धातु रोचते अत्र रुच्यतानां प्रीयमाणः सम्प्रदानकारकं प्राप्नोति
रुच्यते पाणिनिषु वदति रुच्यर्थानां रुचि शब्द क्रियापदम् अत्र रोचते तत्र यः इच्छति प्रीयमाणः यस्य प्रीतिः अथवा यस्याः प्रीतिः सा अथवा सः सम्प्रदानम् अतः तत्र चतुर्थी इदानीं मोदकम् अस्ति कः इच्छति बालकः इच्छति अतः रुच्यु धातु रोचते इच्छति इति पदस्य प्रयोगः नास्ति अत्र रोचते पदस्य प्रयोगः क्रियापदस्य बालकाय मोदकं रोचते किन्तु कः इच्छति बालकः इच्छति अतः बालकः सम्प्रदानं भवति अतः प्रीयमाणः सम्प्रदानम् अत्र चतुर्थी अतः बालकाय मोदकं रोचते अनन्तरं केवलं बालकः एव रोचते अन्य बालकः अपि बालकेभ्यः मोदकं रोचते अनन्तरं बालकाभ्यां मोदकं रोचते स्पष्टम् इदानीम् अत्र बालकः भवति बालकाय वदामि बालकद्वयं भवति बालकाभ्यां वदामि अनन्तरं बालकाः अधिकाः भवन्ति बालकेभ्यः अत्र एकवचनं द्विवचनं बहुवचनं बालकविषये किन्तु रोचते क्रियापदस्य परिवर्तनं न भवति कारणं किम् अत्र बालकः तु चतुर्थी विभक्ति मध्ये भवति क्रियापदं चतुर्थी विभक्ति मध्ये यत् पदम् अस्ति तदनुसृत्य अत्र रूपपरिवर्तनं न भवति एव प्रथमा विभक्ति मध्ये यत् पदम् अस्ति तदनुसृत्य एव अत्र परिवर्तनं भवति इदानीं मोदकं तु एकवचने अस्ति अतः मोदकं रोचते इदानीं पुनः वयं पश्यामः बालकः अस्ति केवलम् एकं मोदकम् इच्छति वा न अधिकमोदकानि अतः बालकाय मोदकानि रोचन्ते इदानीं मोदकानि प्रथमाविभक्ति मध्ये अस्ति बहुवचने अस्ति इति कारणात् रोचन्ते बालकाय मोदकानि रोचन्ते बालकाय मोदके रोचेते बालकाय मोदकं रोचते बालकाय मोदके रोचेते बालकाय मोदकानि रोचन्ते यद्यपि बालक एकवचने अस्ति अत्र मोदकम् इदानीं बालकेभ्यः मोदकानि रोचन्ते बालकेभ्यः मोदके रोचेते इति रूपाणि भवन्ति अत्र दत्तमस्ति एतत् बालकाय मधुरं रोचते रोचते प्रयोगे चतुर्थी तद् उपपदविभक्ति इति वयं वदामः गीतायै नाटकं रोचते अनन्तरं महिलायै सङ्गीतं रोचते महिलायै सङ्गीतं रोचते अत्र अध्यापकाय संस्कृतं रोचते भोजनाय मनोजाय उपन्यासः रोचते सः उपन्यासं बहु इच्छति मनोजाय उपन्यासः रोचते रोचते इत्यस्य प्रयोगे यस्मै रोचते तस्य चतुर्थी विभक्तिः भवति विशेषः यत् रोचते तस्य तु प्रथमा विभक्ति एव मोदकं तु प्रथमा विभक्ति एव भवति यत् रोचते किन्तु यस्य प्रीतिः अस्ति सः अथवा सा चतुर्थी विभक्ति मध्ये भवति बालकः मधुरं इदानीं बालकाय मधुरं रोचते गजः इक्षुदण्डः गजाय इक्षुदण्डः रोचते भगिनी मित्रं भगिन्यै चित्रं भगिनी चित्रं भगिन्यै चित्रं रोचते अंबिका संगीतम् अंबिकायै संगीतं रोचते कार्यकर्ता कार्यं कार्यकर्त्रे कार्यं रोचते मुनिः आश्रमः मुनये आश्रमः रोचते त्वं कदलीफलं तुभ्यं कदलीफलं रोचते शिशुः क्रीडा शिशवे क्रीडा रोचते अहं
शास्त्रम मह्यम शास्त्रम रोचते संततिः संस्कृतिः संततये संस्कृतिः रोचते वयं संस्कृतम् अस्मभ्यं संस्कृतं रोचते महोदय आ अत्र अहं शास्त्रम् अत्र मह्यं शास्त्रं रोचे इति न भवति वा कुत्र अहं शास्त्रम् इति दत्तमस्ति किल तत्र मह्यं शास्त्रम् अहं कुत्र अस्ति एकनिमिषम् अहं शास्त्रं रोचते अत्र किं भवति मह्यं शास्त्रं रोचे इति न भवति वा अत्र उत्तमपुरुषमध्ये प्रथमपुरुष कुत्र अस्ति न न उत्तमपुरुष अहम् इति भवति चेत् न न वस्तु किन्तु उत्तमपुरुषः प्रथमाविभक्ति मध्ये अस्ति वा मह्यं चतुर्थी विभक्ति मध्ये किमपि भवतु क्रियापदं तत् पश्यति वा न पश्यति एव तिरस्करोति किल अतः त्वं वा अहं वा अतः किं करणीयं तस्मै अहं रोचे तादृशं भवति वा अतः अहम् इदानीं वदामि तस्मै अहं रोचे येन कारणेन इदानीम् अहं प्रथमाविभक्ति मध्ये अस्ति सः माम् इच्छति तस्मै अहं रोचे अथवा तस्यै अहं रोचे इदानीं प्रथमाविभक्ति मध्ये यत् अस्ति तदेव पश्य इदानीम् अत्र सर्वं प्रथमपुरुषे अस्ति इति कारणात् प्रथमपुरुषरूपमेव स्वीकरोति इदानीं परिवर्तनं भवती उक्तवती उत्तममेव भवती पृष्टवती इति कारणात् अत्र वाक्यं तस्यै अहं रोचे तस्मै अहं रोचे तेभ्यः अहं रोचे ताभ्यः अहं रोचे समानरीत्या एव त्वम् अपि तस्यै त्वं रोचसे तादृशं रोचते रोचसे रोचसे त्वं रोचसे तस्मै त्वं रोचसे तेभ्यः त्वं रोचसे अथवा ताभ्यः त्वं रोचसे अस्तु स्पष्टं अत्र पुनः नेगेटिव् फीलिङ्ग्स् चत्वारि क्रुध्यति दृह्यति अनन्तरं ईष्यति असूयति पात्रं चतुर्थी विभक्ति मध्ये भवति पात्रम् इत्युक्ते एतेषाम् इदानीं कृष्णः अस्ति शिशुपालः अस्ति कः क्रुध्यति शिशुपालः क्रुध्यति इदानीं तस्य कोपस्य सर्वं केन कारणेन आगच्छति इति ते कोपकारणात् एव आगच्छति इति पाणिनिः वदति अतः कोपस्य कारणं सः चतुर्थी मध्ये भवति इदानीं शिशुपालस्य कोपस्य अथवा दृह्यचिन्तनम् अथवा कुप्यति दृह्यति असूयति सर्वं तत्र मूलकारणं कः कृष्णः एव अतः कृष्णः चतुर्थी विभक्तिं स्वीकरोति शिशुपालः कृष्णाय दृह्यति शिशुपालः कृष्णाय असूयति शिशुपालः कृष्णाय क्रुध्यति शिशुपालः कृष्णाय ईष्यति स्पष्टं कोपस्य पात्रं सम्प्रदानम् अतः तत्र चतुर्थी विभक्ति भवति पुनः इदानीं क्रुध्यति वयं जानीमः क्रोध एव क्रुध्यति कोपः दृह्यति अत्र एकः भेदः अस्ति कोपः अथवा क्रोधः अस्ति चेत् चिन्ता मास्तु किन्तु क्रोधः अस्ति सः किं करोति मां ताडयति तदा दृह्यति पीडनं भवति साक्षात् वयलेन्स् भवति चेत् तत्र दृह्यति इति पदप्रयोगः भवति अनन्तरं ईर्ष्या अस्ति अनन्तरम् असूया अस्ति
पर्यायरीत्या वयं प्रयोगं कुर्मः किन्तु भेदः अस्ति। ईर्ष्या कदा भवति इत्युक्ते मम हस्ते धनं नास्ति, तस्य हस्ते बहु धनमस्ति, अतः तस्य उपरि मम ईर्ष्या भवति। केन कारणेन मह्यं नास्ति, तस्य हस्ते अस्ति, अतः ईर्ष्या। मम तस्य तु बृहत् कार्यानम् अस्ति, मम तु द्विचक्रिका एव अस्ति, अतः ईर्ष्या। स्पष्टं? किन्तु असूया किं भवति इत्युक्ते अहं तं न इच्छामि, सः दानं करोति, उत्तमकार्यं करोति, तत्र अहं किं करोमि, किमपि एक नेगेटिव् आनयामि। सः दानं करोति, स्वस्य कीर्त्यर्थं दानं करोति, दानक्रियायां तस्य इच्छा एव नास्ति। दोष आरोपणं, गुणेषु दोष आरोपणं, तद् असूया। केन कारणेन अहं तं न इच्छामि। मोदीजी किमपि उत्तमकार्यं करोति, तथापि तस्य उपरि किमपि करोति चेत् इदानीम् अहं भिक्षुकेभ्यः 100 रूप्यकाणि ददामि इति चिन्तयतु, सः न श्लाघयति। एषः केवलं 100 रूप्यकाणि ददाति, तस्य हस्ते तु बहु धनमस्ति, किमर्थं 100 रूप्यकाणि न ददाति इति सः वदति चेत् कारणम् असूया। अत्र गुणेषु दोष आरोपणम् असूया। अस्तु, अत्र क्रुध्यति अथवा दृह्यति, ईष्यति अथवा असूयति, एतेषु पात्रं कोपस्य पात्रं तव चतुर्थी विभक्ति मध्ये भवति। इदानीं कंसः कृष्णाय क्रुध्यति, कंसः कृष्णाय दुह्यति। अनन्तरम् अत्र एक टेबल् अस्ति, इदानीं पश्यतु, पूतना कृष्णः दुह्यति, पूतना कृष्णाय दुह्यति, भिक्षुकः धनिकाः असूयति, भिक्षुकः धनिकेभ्यः असूयति। सर्वदा असूया इत्युक्ते यदा अहम् उक्तवान् अत्र गुणसम्पन्नः अस्ति तत्र दोषारोपणम् इति अपि अर्थे भवति, किन्तु पर्यायरीत्या अपि ईर्ष्या अनन्तरम् असूया पर्यायरीत्या अपि प्रयोगः भवति एव। दुर्जनः सज्जनः क्रुध्यति, दुर्जनः सज्जनेभ्यः क्रुध्यति, कौरवाः पाण्डवाः ईर्ष्यति, कौरवाः पाण्डवेभ्यः ईर्ष्यन्ति। अनन्तरं महिषासुरः दुर्गा दुह्यति, महिषासुरः दुर्गायै दुह्यति। अनन्तरं नकुलः सर्पाः असूयति, अनन्तरं नकुलः सर्पेभ्यः असूयति। अनन्तरं किम् अस्ति यत्र, निर्धनाः धनिकाः ईर्ष्यन्ति, निर्धनाः धनिकेभ्यः ईर्ष्यन्ति इति रूपाणि भवन्ति। भवन्तः लिखन्तु। ताटका रामः दृह्यति, ताटका रामाय दृह्यति, चोरः सज्जनाः असूयति, चोरः सज्जनेभ्यः असूयति। क्रुध्यति कुप्यति असूयति ईर्ष्यति दृह्यति इत्येषां प्रयोगः यत्र क्रियते तत्र क्रोधादीनां पात्रस्य चतुर्थी विभक्तिः भवति। उदाहरणं रावणः रामाय क्रुध्यति, रावणः रामाय दृह्यति, रावणः रामाय ईर्ष्यति, रावणः रामाय असूयति। सैनिक एतत् सर्वं भवन्तः कुर्वन्तु। अग्रिम एक अस्ति किमर्थं, तत्रापि तस्य उत्तरं चतुर्थी विभक्ति मध्ये भवति। बालकः पठनार्थं विद्यालयं गच्छति, बालकः पठनाय विद्यालयं गच्छति। बालकः किमर्थं क्रीडाङ्गणं गच्छति, बालकः क्रीडनाय, चतुर्थी क्रीडनाय क्रीडाङ्गणं गच्छति।
तत्रापि चतुर्थी किमर्थम् इति प्रश्नस्य उत्तरं चतुर्थी विभक्ति मध्ये भवितुम् अर्हति अन्यरीत्या अपि भवितुम् अर्हति क्रीडनार्थम् अपि भवितुम् अर्हति बालकः किमर्थं क्रीडाङ्गणं गच्छति बालकः क्रीडनार्थं क्रीडाङ्गणं गच्छति अथवा बालकः क्रीडनाय क्रीडाङ्गणं गच्छति युवकः विदेशं गच्छति युवकः धन संपादनार्थं विदेशं गच्छति युवकः धन संपादनाय विदेशं गच्छति विदेशं किमर्थं गच्छति विदेशं धन संपादनाय गच्छति अत्र पश्यतु सैनिकाः किमर्थम् उद्योगं कुर्वन्ति सैनिकाः देशरक्षणाय उद्योगं कुर्वन्ति छात्राः किमर्थं विद्यालयं गच्छन्ति अत्र अध्ययनं दत्तमस्ति अतः छात्राः अध्ययनाय विद्यालयं गच्छन्ति अनन्तरं जीवनं जनाः किमर्थं भोजनं कुर्वन्ति जनाः जीवनार्थम् अथवा जीवनार्थं भोजनं कुर्वन्ति अथवा जनाः जीवनाय भोजनं कुर्वन्ति ज्ञानार्जनं पर्यटकाः किमर्थं भारतम् आगच्छन्ति पर्यटकः इत्युक्ते ट्रावेलर् पर्यटकाः बहुवचने अत्र दत्तमस्ति पर्यटकाः ज्ञान आर्जनाय भारतम् आगच्छन्ति स्वास्थ्यवर्धनं सर्वे किमर्थं योगासनं कुर्वन्ति सर्वे स्वास्थ्यवर्धनाय योगासनं कुर्वन्ति अनन्तरं मानवकल्याणं भारतीयाः किमर्थं प्रार्थनां कुर्वन्ति भारतीयाः मानवकल्याणाय प्रार्थनां कुर्वन्ति अनुसन्धानम् इत्युक्ते रिसर्च् वैज्ञानिकाः किमर्थं विदेशं गच्छन्ति वैज्ञानिकाः अनुसन्धानाय विदेशं गच्छन्ति बालाः किमर्थं क्रीडाङ्गणं गच्छन्ति अहम् उक्तवान् अनन्तरं वयं किमर्थं मन्दिरं गच्छामः वयं अर्चनाय मन्दिरं गच्छामः प्रार्थना भवति चेत् वयं प्रार्थनायै गच्छामः मन्दिरं गच्छामः पाचकः किमर्थं पाकशालायाम् अस्ति भोजन निर्माणम् दत्तमस्ति पाचकः भोजन निर्माणाय पाकशालायाम् अस्ति अवलोकनं पश्यतु सर्वे किमर्थं तत्र समवेताः अतः समवेताः आगताः मिलिताः सम्मिलिताः समवेताः सन्ति सर्वे अवलोकनाय तत्र समवेताः सन्ति अनन्तरं रामः अत्र कोष्ठकम् अस्ति अत्र रामः विवेकानन्दः बुद्धः तिलकः मदनमोहनः आञ्जनेयः निवेदिता शिवराजः कुम्भकर्णः बसवेश्वरः इति पदानि दत्तानि अनन्तरम् अत्र स्वराज्यप्राप्तिः दीनसेवा रामकार्यं दलितोद्धारः हिन्दुस्वराज्यनिर्माणं निद्रा जनसेवा विश्वविद्यालयस्थापनं लोकाराधनं सनातनधर्मप्रचारः इति अत्र कोष्ठके पङ्क्तिद्वयमस्ति पदानि दत्तानि कोष्ठकं दृष्ट्वा उचितयोगो शब्दयोगो योजनेन कः किमर्थं जीवनं कृतवान् इति लिखन्तु अत्र चतुर्थीरूपम् आवश्यकं किमर्थं रामः लोकाराधनाय जीवनं कृतवान् विवेकानन्दः सनातनधर्मप्रचाराय विदेशं गतवान् बुद्धः जनसेवायै जीवितवान् तिलकः किं स्वराज्य प्राप्त्यै कार्यं कृतवान् इति भवन्तः योजयन्तु अत्र द्वितीय आवली मध्ये यानि पदानि सन्ति तेषां परिवर्तनं करोतु चतुर्थी रूपे तावदेव भवन्तः लिखन्तु अनन्तरम् एतान् श्लोकान् उच्चैः पठन्तु विद्या विवादाय धनं मदाय शक्तिः परेषां परपीडनाय कलस्य साधोः विपरीतमेतत्
ज्ञानाय दानाय च रक्षणाय। अत्र एकः विषयः अस्ति। एकः अन्यं प्रति नयति चेत् तत्र चतुर्थी विभक्ति भवति। एक परिमाणः भवति चेत् अथवा परिवर्तनं भवति चेत्, इदानीं धनम् अस्ति, धनम् अहङ्काराय भवति। सर्वेषां न, केचन जनानां धनम् अहङ्काराय भवति। इदानीम् अत्रापि पश्यतु, किमपि क्रियासम्बन्धः नास्ति, अतः कारकत्वं नास्ति। अत्र धनम् अस्ति, अनन्तरम् अहङ्कारः, नामपदद्वयं, धनम् अहङ्काराय भवति। प्रश्नम्, अत्र धनं किम् अहङ्काराय भवति अथवा धनं दानाय भवति? धनं कीदृशरूपं स्वीकरोति? अहङ्काररूपं स्वीकरोति वा दानरूपं स्वीकरोति वा? अत्र यत् अल्टिमेट् रिसल्ट् तद् चतुर्थी विभक्ति मध्ये भवति। अत्र पश्यतु, विद्या, विद्या विवादाय भवति, विद्या ज्ञानाय भवति। उत्तमजनाः भवन्ति चेत् तदेव तदर्थमस्ति, अथवा दुष्टः भवति चेत् विद्या विवादाय भवति। धनं मदाय, मदम् इत्युक्ते अहङ्कारः, धनं मदाय भवति। शक्तिः, शक्ति इदानीं तस्य परिवर्तनम् अथवा परिमाणं कथं गच्छति इत्युक्ते अन्येषां पीडनाय अपि भवितुमर्हति, अन्येषां रक्षणाय अपि भवितुमर्हति। अतः शक्तिः परेषां परपीडनाय, ये सर्वं केषां कृते? दुर्जनानां। कलस्य, कलह इति दुष्टः, दुष्टानां विद्या विवादाय परिणमति। कलस्य धनं मदाय अहङ्काराय भवति। धनस्य, कलस्य शक्तिः परेषां पीडनाय भवति। अत्र अनन्तरं साधुः, समानमेव, साधोः विपरीतम् एतत्। साधोः विद्या विवादाय न भवति, ज्ञानाय भवति। साधोः विद्या धनं दानाय भवति। साधोः शक्ति परेषां रक्षणाय भवति। इदानीम् अहं यत् उक्तवान् सुलभ एक सुभाषितम्, अत्र एकः अंशः अपि अस्ति, अत्र तस्य पाठः अपि अभवत्। इदानीं यत्किमपि अन्यं प्रति नयति तदा यत् अन्यरूपं फलं चतुर्थी विभक्ति मध्ये भवति। इदानीं किं कुर्मः? प्रातःकालभ्रमणम् आरोग्याय भवति। प्रातःकालभ्रमणम् आरोग्याय, प्रातःकालभ्रमणं कुत्र नयति? अस्माकम् आरोग्यं प्रति नयति इति कारणात् फलितांशः आरोग्यम्, अतः प्रातःकालभ्रमणम् आरोग्याय भवति। ये सर्वं सम्भाषणे बहु लाभाय भवति एतदपि। अनन्तरम् अधिक मिष्टान्नं, अधिक मिष्टान्न खादनं रोगाय भवति। दुष्टस्य विद्या विवादार्थमेव भवति, तस्य धनं मदाय, शक्तिः च अन्यान् पीडयितुम् एव भवति। परन्तु सज्जनस्य तु विद्या ज्ञानदानाय, ज्ञानं विद्या ज्ञानदानाय, धनं दानार्थं, शक्तिः रक्षणार्थं च भवति। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः। अत्र वेदसे, वेद ब्रह्म, वेदसे चतुर्थी रूपं। वेदाः प्रथमाविभक्ति एकवचनं वेदाः भवति, चतुर्थदा वेदाः भवति। रामाय नमः, रामभद्राय नमः, रामचन्द्राय नमः इति अस्ति इति कारणात् चतुर्थी विभक्ति रूपाणि अत्र उपयुक्तानि, चतुर्थी रूपाणि भवन्ति। रामचन्द्राय नमः, वेदसे सृष्टिकर्त्रे नमः, रघुनाथाय नमः, सीताय नमः, पतये नमः, सर्वेषां नाथाय च नमः। परोपकाराय फलन्ति वृक्षाः, परोपकाराय वहन्ति नद्यः, परोपकाराय दुहन्ति गावः, परोपकारार्थम् इदं शरीरम्। पुनः अत्र पश्यतु, एक उद्देशः, वृक्षाः फलन्ति, परोपकाराय फलन्ति। अत्र कार्यस्य उद्देशः परोपकारं, तदपि चतुर्थी। वृक्षः परोपकाराय फलति, अथवा वृक्षाः परोपकाराय फलन्ति। परोपकार अत्र चतुर्थी रूपं स्वीकरोति।
नदी जलं वहति नदी अथवा नद्यः वहन्ति नद्यः जलं परोपकाराय वहन्ति उद्देशः परोपकारः अतः उद्देशः चतुर्थी विभक्तिं स्वीकरोति नद्यः वहन्ति परोपकाराय गावः दुहन्ति परोपकाराय धेनुः दुहन्ति क्षीरं दुग्धं दुहन्ति अत्र उद्देशः परोपकाराय दुहन्ति गावः परोपकारार्थम् इदं शरीरम् अस्तु वृक्षाः अन्येभ्यः उपकारं कर्तुम् एव फलन्ति नद्यः अपि परोपकारार्थमेव प्रवहन्ति धेनवः परसाहाय्यार्थमेव क्षीरं यच्छन्ति अतः एतत् शरीरं परोपकाराय एव अस्ति उत्तमं किमपि सन्देहः अस्ति वा पृच्छन्तु एकवादपर्यन्तं भवतु पृच्छतु भगिनि महोदय तत्र प्रथमश्लोकमध्ये खलस्य इति शब्दस्य प्रयोगः किमर्थं दृष्टः कलस्य इत्युक्ते दुष्टस्य विद्याविवादाय दुष्टस्य धनं मदाय दुष्टस्य शक्तिः परेषां परपीडनाय साधोः विद्या ज्ञानाय साधोः धनं दानाय साधोः शक्तिः परेषां न श्रूयते महोदय उत्तमम् इदानीम् अवगतं वा भगिनी कलह इत्युक्ते दुष्टः अत्र एक एव विषयः धनं धनम् एक सज्जनस्य हस्ते भवति चेत् सः दानं करोति धनं यस्य दुष्टस्य हस्ते भवति चेत् तस्य अहङ्कारस्य वर्धनं भवति अतः वयं कलम् इति पदं प्रथम फस्ट् लैन् योजनीयं तत्र योजनीयं सुभाषितं एतद् भवति कुत्र अन्वेति इति अस्माभिः करणीयं किल अतः एव कलस्य साधोः विपरीतम् एतत् एकम् अन्यं विपरीतरीत्या अत्र परिणमति अस्तु महोदय अत्र तदनन्तरं यच्छति ददाति इति पदद्वयं मध्ये कः भेदः महोदय किमपि भेदः नास्ति किन्तु यच्छति इम्पर्फेक्ट् इति वक्तुं शक्नुमः यच्छति तस्य इत्वा स्वान्तपदं नास्ति यच्छति तत्त्वा एव उपयोगः भवति महोदय साधारणतया कोऽपि पुस्तकं मां ददातु इति वदन्ति चेत् तद् अशुद्धमेव किल अशुद्धमेव मह्यं ददातु इति वक्तव्यम् अस्तु महोदय धन्यवादः वदतु महोदय भवान् किमपि वक्तुम् इष्टवान् किल वदतु जि महोदय भूतकाल अभ्यासे एकः प्रश्नः अस्ति वदामि वा वदतु अभियन्ता नूतन गृहं कृतवान् अभियन्ता नूतन गृहम् आकरोत् वाक्ये मध्ये भेदः अस्ति वा किम् अकरोत् कृतवान् भेदः अस्ति किल अकरोत् तु लङ् कृतवान् एतद् कृदन्तम् अपठत् लङ् पठितवान् कृदन्तम् पठितवान् क्रियापदमेव नास्ति पठितवान् नामपदम् अपठत् क्रियापदम् सो परीक्षा मध्ये भूतकाल लिखतु means we only write अकरोत् not कृतवान् न न न भूतकालं लिखतु इति भवति चेत् भवतः एतत् अनुमतिः अस्ति बालकः पठितवान् लिखतु तदपि भूतकाल एव बालकः अपठत् लिखतु तदपि भूतकाल बालकः पठति स्म लिखतु तदपि भूतकाल किन्तु एतस्य लङ् रूपं लिखतु इति वदति चेत् तत्र लङ् भवितव्यम् धन्यवादः महोदय धन्यवादः उत्तमम् अन्य किमपि सन्देहः अस्ति वा चतुर्थी विभक्ति बहु बृहत् अस्ति पुरुषः ग्रामं गच्छति पुरुषः ग्रामाय गच्छति अत्र विकल्परीत्या चतुर्थी अपि भवति कर्म क्रियायाः कर्म
सामान्यतया कर्तरी प्रयोगे द्वितीयविभक्तिं स्वीकरोति। वयं सर्वं वयं जानीमः एव, बालकः ग्रामं गच्छति, बालकः ग्रामाय गच्छति अपि शुद्धम्। अतः बहुत्र चतुर्थीविभक्तेः प्रयोगः भवति। अहं सर्वं न उक्तवान्, न आवश्यकम्, अत्र पुस्तके अपि सर्वं नास्ति। अस्तु महोदय, धन्यवादः। अनन्तरं किमपि सन्देहः अस्ति वा? सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। श्री गुरुभ्यो नमः। हरिः ॐ।